ಶ್ರೀನಿವಾಸ ಸಂಘದ ಪರವಾಗಿ ಅವರಿಗೆ ಧನ್ಯವಾದ ತಿಳಿಸುತ್ತಾ ಇನ್ನು ಮುಂದೆ ಇಲ್ಲೇ ಪ್ರಸಿದ್ಧರಾದ ನಮ್ಮ ಬಾಲಾಜಿಯವರು ನ್ಯಾಯಾಮೃತ ಬಗ್ಗೆ ಒಂದು 45 ನಿಮಿಷಗಳ ಕಾಲ ಅದರ ಒಳಗೆ ಮುಗಿಸ್ಬೇಕಂತ ಅವರ ಹತ್ರ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತಾ ಇದ್ದೀವಿ. ದುರ್ವಾದಿಧ್ವಾಂತರವಯೇ ವೈಷ್ಣವೀಂದೀವರೆಂದವೇ ಶ್ರೀರಾಘವೇಂದ್ರ ಗುರವೇ ನಮೋ ಅತ್ಯಂತ ದಯಾಳವೇ. ಉಪಸ್ಥಿತಾನ್ ವಿದುಷಃ ದಂಡವತ್ ಪ್रणिपत्य ನ್ಯಾಯಾಮೃತ ಪ್ರಕರಣೆ ತತ್ರ ನ್ಯಾಯಾಮೃತ ಗ್ರಂಥೆ ದೇಹಾತ್ಮೈಕ್ಯ ಅಧ್ಯಾಸಭಂಗ ಪ್ರಕರಣಮಧಿಕೃತ್ಯ तत्र निरूप्यते. तत्र देहात्मैक्य अध्यासस्य निराकरणं व्यासतीर्थैः क्रियते. अस्य प्रकरणस्य संगतिः बहुधा वक्तुं शक्यते. इत्युक्ते तरङ्गिणीकारैः एवं तत्र संगतिः प्रदर्शिता. अहमर्थस्य अनात्मत्वे अहमर्थः अनात्मा इति अद्वैतिनां मतं. यदि अहमर्थः अनात्मा तर्हि देहादीनाम् इन्द्रियाणाञ्च आत्मनि अध्यासः इति कथं? यतोहि अहमर्थस्य अनात्मत्वे आत्मनि अध्यासः इति वक्तुं नैव शक्यते. अहमर्थे एव अध्यासः इति वक्तव्यम् इति तरङ्गिणीकारैः तत्र अवतरणिका दीयते. अथवा एवमपि वक्तुं शक्यते, एतावत्पर्यन्तं बाह्यप्रपञ्चस्य अध्यस्तत्वं खण्डयित्वा इदानीम् आन्तरप्रपञ्चस्य अध्यस्तत्वं खण्डयन्ति व्यासतीर्थाः इत्यपि अवतरणिका तत्र दातुं शक्यते. प्रथमतः अस्य प्रकरणस्य सम्यक् अवगमनार्थम् अद्वैतीनां मतं किमस्ति अत्र इति अस्माभिः चिन्तनीयम्. अध्यासविषये शङ्कराचार्यैः सूत्रभाष्यस्य आरम्भे अध्यासभाष्यमिति रचितमस्ति. तस्य व्याख्यानानि बहूनि वर्तन्ते. विवरणमतमस्ति, भामतीमतमस्ति, एवं संक्षेपशारीरिककारः किमपि वदति. तत्र अहं विवरणमतानुसारेण अध्यासभाष्यस्य तात्पर्यं किम् इति वक्तुं प्रयते. यतोहि भामतीमते अविद्या जीवाश्रिता, ब्रह्मस्तु अविद्यायाः विषयः इति वदन्ति. तस्मात् तत्र बहु क्लेशः स्यात्. अन्योन्याश्रयशङ्का, अविद्यायाः स्वनिर्वाहकत्वं वक्तव्यम् इत्येवं रीत्या तत्र विचारः गच्छति. विवरणमते चिन्मात्रमेव अज्ञानस्य आश्रयः स एव च विषयः. तन्मतरीत्या अध्यासभाष्यस्य किं प्रयोजनम् इति चिन्तनीयम्. अतातो ब्रह्मजिज्ञासा इति ब्रह्ममीमांसाशास्त्रस्य आदिमं सूत्रं वर्तते. अद्वैतमतानुसारेण सूत्रस्य एवम् अर्थः अथ इत्यस्य साधनचतुष्टयसम्पत्त्यनन्तरम् इति अनन्तर्यार्थः. अतः इत्यस्य साधनचतुष्टयसम्पत्तिमत्वादेव हेतोः इति हेत्वर्थः. ब्रह्मजिज्ञासा कर्तव्या इत्यस्य ब्रह्मजिज्ञासा प्रयोज्य वेदान्तविचारः कर्तव्यः इति तदर्थः इति स्थितिः. अत्र इदं ब्रह्ममीमांसाशास्त्रम् अधिकरणशैल्या प्रवर्तते इति कृत्वा प्रत्येकम् अधिकरणेपि पूर्वपक्षः कः, सिद्धान्तश्च कः इति निरूपणीयम्. अत्र पूर्वपक्षः किं भवति? विषयप्रयोजनादि नास्ति इति कृत्वा शास्त्रमिदम् अनारम्भणीयम् इति. सिद्धान्ते तावत् विषयो वर्तते, प्रयोजनमपि अस्ति, अधिकारी अपि वर्तते इति कृत्वा शास्त्रमिदम् आरम्भणीयम् इति सिद्धान्ते उच्यते. अस्य शास्त्रस्य विषयः ब्रह्मैव, प्रयोजनं तावत् ज्ञातं ब्रह्म, अज्ञातं ब्रह्म विषयः, ज्ञातं ब्रह्म प्रयोजनम् इति. परन्तु अध्यासभाष्ये किं क्रियते? शङ्कराचार्यैः अध्यासभाष्ये अहं ब्राह्मणः, अहं मनुष्यः इत्यादीनां प्रत्ययानां
अभ्रमत्वमाशङ्क्य इत्युक्ते तेषां याथार्थ्यमाशङ्क्य भ्रमत्वं संस्थापितं। यदि अध्यासभाष्यम् अस्य प्रथमसूत्रस्य व्याख्यानरूपम् इति वक्तव्यं चेत् सूत्रभाष्ययोः व्याख्यानव्याख्येयभावः सम्पादनीयश्चेत् तर्हि प्रथमसूत्रेण यः अर्थः प्रतिपाद्यते तदर्थोपपादकत्वम् अस्य भाष्यस्य वक्तव्यम् अस्माभिः। तत् कथं? यतोहि अध्यासः प्रथमसूत्रे नोक्तः। तन्मतानुसारेण अध्यासप्रतिपादनं सूत्रकारैः ओं तद्गुणसारवत्वात् तु तद्भ्यपदेशः प्राज्ञवत् इत्यस्मिन् सूत्रे एव अध्यासः निरूपितः इति तन्मतं। तर्हि अत्र भाष्यकारेण अत्र अध्यासभाष्यस्य आनयनं कुतः? सङ्गतिः का इत्युक्ते एवमस्ति तत्र सङ्गतिः। ब्रह्मविषयः इत्युक्तं, तर्हि ब्रह्मशब्दार्थः कः इति चिन्तनीयं। बृहपरिवृद्धौ इति धातोः सकाशात् निष्पन्नोऽयं शब्दः। तर्हि तस्य शब्दस्य अपरिच्छिन्नम् इत्यर्थः। ब्रह्मशब्दस्य वस्तुतः कः अर्थः? प्रत्यगभिन्नं वस्तु इत्यर्थः ब्रह्मशब्दस्य। तत् कथं लभ्यते इत्युक्ते बृहपरिवृद्धौ इति धातोः सकाशात् निरतिशय बृहत् इत्यर्थः लभ्यते। तस्यैव पर्यायार्थः अपरिच्छिन्नम् इति। अपरिच्छिन्नं नाम किमपेक्षया अपरिच्छिन्नम् इति चेत् देशतः कालतः वस्तुतः इति अपरिच्छिन्नम्। तर्हि देशतः परिच्छेदः, कालतः परिच्छेदः, वस्तुतः परिच्छेदः इति वक्तव्यं। देशतः कालतः परिच्छेदश्च ज्ञायते। वस्तुतः परिच्छेदो नाम भेदीय प्रतियोगिता इदमेव वस्तुतः परिच्छेदो नाम। अर्थात् स्वभिन्नवस्तुकत्वं तावदेव तदर्थः। इत्युक्ते तादृशवस्तु अनुयोगिक भेदीय प्रतियोगिता ब्रह्मणि वर्तते इति अर्थः सिद्ध्यति। तर्हि प्रत्यगभिन्नत्वं ब्रह्मणः न लभ्यते। तस्मात् किं कर्तव्यं? तादृशभेदः मिथ्याभूतः इति साधनीयम् अस्माभिः। तत् कथं साध्यते? यावत्कालपर्यन्तम् अहं ब्राह्मणः, अहं मनुष्यः इति प्रत्ययः वर्तते इत्यादि प्रत्ययैः एकेन प्रत्ययेन भेदः न विषयीक्रियते। अहं मनुष्यः इति प्रत्ययेन भेदः न ज्ञायते। अहं मनुष्यः, अहं ब्राह्मणः इत्यादि प्रत्ययैः भेदः ज्ञायते। तर्हि तादृशभेदज्ञानं ब्रह्मणः प्रत्यगभिन्नत्वे प्रतिबन्धकं, प्रत्यगभिन्नत्वप्रतिपत्तौ प्रतिबन्धकं तादृशभेदज्ञानं। तन्निवारणार्थम् एतादृशप्रत्ययानां भ्रमत्वं वक्तव्यं। तदेव अध्यासभाष्यं करोति। अहं मनुष्यः, अहं ब्राह्मणः इत्यादि प्रत्ययानां यदि भ्रमत्वम् उच्यते तर्हि ब्रह्मणः प्रत्यगभिन्नत्वसिद्धिः सुलभेन भवति इति कृत्वा विषय उपपादकत्वेन अध्यासभाष्यस्य प्रथमसूत्रेण सङ्गतिरस्ति। किञ्च प्रयोजन उपपादकत्वेनापि अध्यासभाष्यस्य प्रथमसूत्रेण सह सङ्गतिरस्ति इति वदन्ति। तत् कथम् इत्युक्ते प्रयोजनं किं? बन्धनिवृत्तिः प्रयोजनं। कः बन्धः अत्र? अहं मनुष्यः, अहं ब्राह्मणः इति ज्ञानमेव अत्र बन्धः। तादृशबन्धस्य निवृत्तिः अपेक्षते चेत् ब्रह्मज्ञानेन तस्य निवृत्तिः इति। ज्ञानेन बन्धस्य कथं निवृत्तिः? तर्हि ज्ञानम् अज्ञानस्य वा तदुपादानकस्य वा निवर्तकमिति लोके दृष्टं। तर्हि ज्ञानेन बन्धस्य निवृत्तिरस्ति चेत् तर्हि बन्धः अज्ञानात्मकः अथवा अज्ञानकार्यभूतः इति वक्तव्यं। तस्मात् तस्य मिथ्यात्वं प्रतिपाद्यते चेत् प्रयोजनमपि सिद्ध्यति इति कृत्वा अध्यासभाष्यस्य एवं प्रथमसूत्रस्य च व्याख्यानव्याख्येयभावसम्बन्धः वर्तते। तस्माद् अध्यासः वर्तते। तत्प्रहाणाय एव इदं शास्त्रं सर्वाण्यपि विधिनिषेधानि शास्त्राणि सर्वाण्यपि अध्यासमूलकान्येव इति शङ्कराचार्यैः भाषितं। तदुपरि आनन्दतीर्थभगवत्पादाचार्यैः टीकाकृत्पादैः उक्तरीत्या व्यासतीर्थाः इदानीं वादमारभन्ते। देहात्मैक्य अध्यासे किं प्रमाणं? लक्षणस्य विचारः न क्रियते। प्रमाणं खण्डितं चेत् तत् खण्डितप्रायमेव। तस्मात् प्रमाणं किम् इति पृच्छते। अहं ब्राह्मणः इति प्रत्यक्षं प्रमाणम् इति।
कथं तत् प्रत्यक्षं प्रमाणं भवितुमर्हति इत्युक्ते अहमर्थः आत्मा ब्राह्मणशब्दार्थः ब्राह्मणत्वजात्यवच्छिन्नः इति अर्थः। इत्युक्ते ब्राह्मणत्वजात्यवच्छिन्नं शरीरमेव ब्राह्मणशब्दार्थः इति तन्मतं। तयोः सामानाधिकरण्येन प्रतीतिः वर्तते इति कृत्वा तयोः ऐक्याध्यासः इति। कथम् इत्युक्ते अहमर्थे ब्राह्मणत्ववैशिष्ट्यं ज्ञायते, वस्तुतः ब्राह्मणत्वं ब्राह्मणशरीरे वर्तते, अहमर्थे नास्ति, आत्मनि नास्ति। तर्हि एतादृशप्रतीतिः कथम् उपपादयितुं शक्यते? देहात्मनोः ऐक्याध्यासः वर्तते चेदेव ब्राह्मणत्वं शरीरे विद्यमानम् आत्मनि भासते इति वक्तुं शक्यते इति अहं ब्राह्मणः इति प्रत्यक्षम् अत्र देहात्मैक्याध्याससद्भावे प्रमाणम् इति एकम्। द्वितीयं प्रमाणं तावत् ब्राह्मणो यजेत इति श्रुतिः। इयं श्रुतिः कथं प्रमाणम् इत्युक्ते यजेत इत्यत्र नियोगः ज्ञायते। तर्हि नियोज्यस्य अपेक्षा भवति। कः नियोज्यः? चेतनः एव नियोज्यः भवति, न तु जडपदार्थः। तर्हि श्रुतौ ब्राह्मणशब्दार्थः यदि ब्राह्मणत्वावच्छिन्न शरीरम् इति स्वीक्रियते चेत् जडपदार्थमुद्दिश्य नियोगः नैव कर्तुं शक्यते इति कृत्वा तत्र क्लेशः स्यात्। तस्मात् तत्र ब्राह्मणशब्दार्थः कः? ब्राह्मणत्वावच्छिन्न देहैक्याध्यासवान् आत्मा इति तदर्थः। तस्मात् इयं श्रुतिरपि ऐक्याध्यासे प्रमाणम् इति तेषाम् आशयः। अपि च मीमांसकमतरीत्यापि इदं चिन्तयितुं शक्यते। यजेत इत्यनेन आख्यातप्रत्ययेन भावना उच्यते इति तन्मतं। भावना नाम कृत्यपरपर्याया भावना। वैयाकरणानां मतानुसारेण आख्यातार्थः कर्ता, भावना च आक्षेपलभ्या। यतोहि कृतिमान् कर्ता, तस्मात् कृतेः आक्षेपलभ्यत्वं वैयाकरणैः स्वीक्रियते। मीमांसकैस्तावत् आख्यातार्थः कृतिरेव, कृत्या कर्ता आक्षिप्यते, कृतेः साश्रयकत्वात् कृत्या कर्ता आक्षिप्यते इति मीमांसकाः वदन्ति। तर्हि आक्षेपलभ्यः यः पदार्थः सः कथं लभ्यते मीमांसकमतानुसारेण इत्युक्ते कर्तृत्वाश्रयतया लभ्यते। वस्तुतः तस्मिन् पदार्थे कर्तृत्वं नास्ति, आत्मनि कर्तृत्वं नास्ति, तथापि कर्तृत्वाश्रयतया एव सः आक्षेपलभ्यः भवति इति कृत्वा तत्ते अनेन मार्गेणापि इयं श्रुतिः देहैक्याध्यासं प्रतिपादयति इति अद्वैतीनां मतं। तृतीयं प्रमाणम् अन्यतानुपपत्तिरूपं। सुषुप्तौ प्रमातृत्वादिकं नास्ति, जाग्रदवस्थायां प्रमातृत्वादिकं वर्तते, अहं भोक्ता अहं कर्ता इति ज्ञानमस्ति। अस्मात् कारणात् देहैक्याध्यासो नाम मनोवृत्तिरूपः। सुषुप्तौ ज्ञानसामान्यस्यैव अभावात् तत्र मनोवृत्तिज्ञानमपि न भवति। तस्मात् कारणात् तत्र प्रमातृत्वं भोक्तृत्वं सर्वं न प्रतीयते, जाग्रदवस्थायाञ्च प्रतीयते। यदि कर्तृत्वभोक्तृत्वादयो धर्माः आत्मनिष्ठाः स्युः तर्हि सुषुप्तौ अपि प्रतीयेरन् न प्रतीयन्ते। तस्मात् किं वक्तव्यम्? एतादृश अन्यतानुपपत्तिप्रमाणबलात् देहात्मैक्य अध्यासो वर्तते इति सिद्ध्यति इति प्रमाणत्रयम् अद्वैतिभिः प्रदर्शितं। तदुपरि व्यासतीर्थाः खण्डनं कुर्वन्ति। एतावत्पर्यन्तं सम्यक् उपन्यस्तं त्वया। देहेन्द्रियादीनाम् आत्मनि यः अध्यासः त्वया उक्तः स च अध्यासः अहमर्थस्य आत्मविषयक अहमर्थः आत्मा इति भवति चेदेव देहेन्द्रियादीनाम् आत्मनि अध्यासः इति वक्तुं शक्यते। त्वयैव चिदचित्सम्मलनात्मकत्वम् अङ्गीकृतम् अहमर्थस्य। इत्युक्ते अन्तःकरणविशिष्टः आत्मा एव अहमर्थः इति तन्मतं। तस्मात् कारणात् अहमर्थे देहेन्द्रियादीनाम् अध्यासः अस्ति इति वदतु, क्लेशो नास्ति। आत्मनि देहेन्द्रियादीनाम् अध्यासः इति नैव धैर्येण त्वया वक्तुं शक्यते इति प्रथममेव प्रहारं व्यासतीर्थैः कृतं। तदुपरि अस्तु वा अध्यासः देहेन्द्रियादीनाम् आत्मनि अध्यासः वर्तते इति स्वीकुर्मः, तत्र किं प्रमाणमिति पृष्टे प्रत्यक्षं प्रमाणमिति त्वया नैव वक्तुं शक्यते। कुतः इत्युक्ते अस्माभिः पूर्वतनप्रकरणेषु प्रत्यक्षस्य जात्या उपक्रमादिन्यायश्च प्राबल्यम् इत्यादि प्रकरणेषु किं कृतं? प्रत्यक्षस्य प्राबल्यं समर्थितं।
अनुमान आगमेभ्यः प्रत्यक्षस्य प्राबल्यं समर्थितं तद्विरोधीनां प्रमाणानाम् इतरेषाम् अप्रामाण्यमपि समर्थितम् उदाहरणार्थम् एकमुच्यते वाक्यमे एवं श्रूयते ऐन्द्रिया गार्हपत्यमुपतिष्ठते इति श्रूयते तत्र ऐन्द्रिया इत्यनेन लिङ्गं द्विविधं शब्दसामर्थ्यरूपम् अर्थसामर्थ्यरूपं तत्र शब्दसामर्थ्यरूपलिङ्गेन किं भवति इन्द्रप्रकाशनाङ्गत्वम् अस्य मन्त्रस्य ऐन्द्रियारिचः इन्द्रप्रकाशनाङ्गत्वम् इति शब्दसामर्थ्यरूपलिङ्गवशात् ज्ञायते किन्तु गार्हपत्यम् उपतिष्ठते इत्यनेन तत्र द्वितीया श्रुतिः श्रूयते तत्र तेषां मते लिङ्गं श्रुतिं कल्पयित्वा एव विनियोजकं श्रुतिश्च साक्षात् विनियोक्त्री तस्मात् कारणात् गार्हपत्यमुपतिष्ठते इत्यत्र द्वितीया श्रुत्या साक्षादेव गार्हपत्योपस्थापनाङ्गत्वम् ऐन्द्रियारिचः ज्ञायते शीघ्रोपस्थितिः जाता किन्तु लिङ्गं किं करोति श्रुतिं कल्पयित्वा विनियोगं करोति तस्मात् तत्र लिङ्गस्य दौर्बल्यं श्रुत्या लिङ्गस्य कार्यं यदस्ति तद् बाध्यते इति मीमांसकैः स्वीकृतं तद्वत् व्यासतीर्थाः तद्दृष्टान्तं प्रदर्श्य प्रत्यक्षेन जगतः सत्यत्वं ज्ञायते भवान् अनुमानप्रयोगं कृत्वा परं प्रति बोधयति सः विमतम् इत्यादृश्यत्वादिति परार्थानुमानमेव परप्रतिपत्त्यर्थमेव सः वाक्यं प्रयुङ्क्ते तत्र परस्य बोधः तत्र शाब्दबोधः ततः व्याप्तिज्ञानं तदुपरि परामर्शः पक्षता परामर्शः तदनन्तरम् अनुमितिः तावता प्रत्यक्षेन जगतः सत्यत्वं ज्ञातं प्रत्यक्षञ्च निवृत्तव्यापारं भवति तस्मात् प्रत्यक्षस्य प्राबल्यमेव वक्तव्यं न तु दौर्बल्यं अनुमानागमेभ्यः अस्य दौर्बल्यं नैव वक्तुं शक्यते तद्विरोधीनामेव प्रमाणानाम् अप्रामाण्यम् इति प्रत्यक्षस्य जात्या उपक्रमादिन्यायश्च प्राबल्यम् इत्यादि प्रकरणेषु अस्माभिः संस्थापितं वर्तते यदि देहात्मैक्याध्यासविषये प्रत्यक्षं प्रमाणमिति वदति भवान् तर्हि वस्तुतः अद्वैतिनापि देहात्मनोः भेदः अङ्गीकृतः अध्यासस्तु वर्तते इति सः वदति तर्हि तादृशभेदः कथं ज्ञायते प्रत्यक्षम् ऐक्याध्यासे प्रमाणं जातं तर्हि भेदः कथं ज्ञायते अनुमानेन आगमेन इति वक्तव्यम् अस्तीत्येवोपलब्धव्यः इति आगमेन वर्तते अस्माकं मते अस्तीत्येवोपलब्धव्यः इत्यस्य अन्यः अर्थः उच्यते तन्मतानुसारेण अस्तीत्येवोपलब्धव्यः इत्यस्याः श्रुतेः देहादन्यः आत्मा अस्ति इत्येव ज्ञातव्यम् इति तन्मतानुसारेण व्याख्यानं क्रियते तस्मात् एतेषाम् आगमानुमानप्रवृत्तीनां प्रत्यक्षेण बाधः स्यात् तर्हि ऐक्याध्यासस्य सर्वथा तथैव स्थानं भवति एते अनेन अनुमानेन वा आगमेन वा ऐक्याध्यासस्य निवृत्तिरेव न भवति अतः प्रत्यक्षं प्रमाणमिति नैव वक्तुं शक्यते इति तदुपरि अद्वैतसिद्धिकारः शङ्कते तत् कथं वक्तुं शक्यते यतोहि प्रत्यक्षम् चन्द्रस्य प्रत्यक्षं भवति अतीव समीपस्थः चन्द्रः इति प्रत्यक्षं भवति तस्य आगमेन अनुमानेन वा बाधः दृष्टः अशीतिसहस्रयुक्तानि इति आगमेन तस्य बाधः लोके दृष्टचरः तर्हि चन्द्रपरिमाणप्रत्यक्षस्य यथा आगमेन बाधः अस्ति तद्वत् देहात्मैक्याध्यासविषये प्रत्यक्षं प्रमाणमिति वदामः तस्य अत्र कथं बाधः तद्वत् अत्रापि अस्माभिः उच्यते इति चेत् तत्र व्यत्यासो वर्तते चन्द्रपरिमाणप्रत्यक्षं दूरस्तत्वादिदोषयुक्तं दत्तावकाशं स तु उदेति किन्तु देहात्मैक्याध्यासस्य प्रत्यक्षविषयत्वे तत्र प्रत्यक्षे कः दोषः अस्ति किं च बाधकमस्ति त्वया निर्वचनीयं वक्तुं न शक्यते चेत् तर्हि बाधकाभावात् तस्य बाधः नास्ति अस्तु बाधकमस्ति इति अथवा दोषः वर्तते इति वदतु भवान् तर्हि दोषः अस्ति चेत् तस्य ज्ञानान्तरेण बाधः वक्तव्यः तर्हि किं जातं ब्रह्मज्ञान इतरज्ञानबाध्यत्वं देहात्मैक्य अध्यासप्रत्यक्षे आगतं तर्हि तस्य प्रातिभासिकत्वं यथा इदं रजतमिति ज्ञानस्य ब्रह्मज्ञानेतरज्ञानबाध्यत्वात् प्रातिभासिकत्वं
तद्वत् अस्यापि ज्ञानस्य प्रातिभासिकत्वम् इति जातम्। अस्तु स्वीक्रियते इति चेत् इष्टापत्तिः नैव दातुं शक्यते। कुतः देहात्मैक्य अध्यासे किं प्रमाणमिति पृष्टे प्रत्यक्षं प्रमाणमिति वदति, तस्य पुनः प्रातिभासिकत्वे तस्य प्रमाणत्वेन उदाहरणमेव न शक्यते। रजतविषये किं प्रमाणमिति प्रश्ने कृते इदं रजतमिति प्रातिभासिकं ज्ञानं प्रमाणमिति कोऽपि स्वस्तात्मा वदति वा? नैव। तद्वत् इदमपि प्रमाणम् इति न वक्तुं शक्यते त्वया इति एकः दोषः, सिद्धिकारस्य उपरि दोषः उक्तः। तत्र अपरोपि दोषः वर्तते। देहस्य आत्मनि अध्यासः, इन्द्रियस्य आत्मनि अध्यासः इति उक्तं। युगपदेव देहेन्द्रियादीनाम् आत्मनि अध्यासः इति अध्यासभाष्ये शङ्कराचार्यैः उक्तमस्ति। तत्र देहस्य अध्यासे अहं ब्राह्मणः इति प्रत्यक्षं प्रमाणमिति उक्तम्। इन्द्रियादीनाम् अध्यासे किं प्रमाणम् इति चेत् इन्द्रियादीनाम् आत्मनि अध्यासे किं प्रमाणम् इति चेत् अहं काणः इति प्रतीतिः प्रमाणमिति। अत्र श्रीनिवासतीर्थैः प्रातस्मरणीयैः अत्र सम्प्रदायः अस्ति इति व्याख्यानं क्रियते। कः सम्प्रदायः इत्युक्ते सूत्रमेकमस्ति, येनाङ्गविकारः इति व्याकरणसूत्रं, कारकप्रकरणे विद्यमानं सूत्रं। तत्र वृत्तिः एवमस्ति, येन अङ्गेन विकृतेन अङ्गिनः विकारो लक्ष्यते ततस्तृतीया स्यात् इति वृत्तिरस्ति। कौमुदीकारैः कृता वृत्तिः, काशिकाकारैरपि तदेव उक्तं। तत्र अक्ष्णाकाणः इति उदाहृतं। तत्र येनाङ्गविकारः इत्यत्र येन इति पदसद्भावात् अङ्गेन इति पदस्य अध्याहारः क्रियते सूत्रे। तत्रैव सूत्रघटक अङ्गशब्दस्य कः अर्थः इत्युक्ते सूत्रघटक अङ्गशब्दस्य अङ्गी इत्यर्थः। कुतः इत्युक्ते अङ्गशब्दस्योपरि अर्ष आदिभ्यो अच इति सूत्रेण मतुवर्तक अच् प्रत्ययान्तत्वेन सः शब्दः विवक्षितः। तस्मात् तत्र अङ्गशब्दस्य अङ्गी इत्यर्थः, येन शब्देन अङ्गस्य अङ्गेन इति अध्याहारः क्रियते। तथा च येन अङ्गेन विकृतेन अङ्गिनः विकारो लक्ष्यते ततस्तृतीया स्यादिति सूत्रार्थः निष्पन्नः। तत्र अक्ष्णाकाणः इत्युक्ते काणत्वं वस्तुतः इन्द्रियगतः धर्मः, इन्द्रियगतः विकारविशेषः काणत्वरूपधर्मः। तस्य अहमर्थे अध्यासः अपेक्षते चेत्, वक्तव्यं चेत् इन्द्रियस्य आत्मनि अध्यासः वक्तव्यः, तदानीमेव काणत्वस्य आत्मनि अध्यासः वक्तुं शक्यते इति कृत्वा तत्र तादृशसूत्रेपि तथैव व्याख्यातं। तत्र विकृतिः अङ्गस्य, किन्तु अङ्गिनः विकृतिः लक्ष्यते तेन, तस्मात् तत्र एवं वक्तव्यम्, अध्यासो वक्तव्यः इति उक्तं। प्रसङ्गादिदमुच्यते। तत्र नागेशभट्टैः इदं विचारितं, खानशब्दस्य कः अर्थः? अक्षिसम्बन्धविशिष्टः कश्चन विकारविशेषः इत्येव वक्तव्यं। केवलविकारविशेषः इत्युच्यते चेत् कुत्र तस्य सम्बन्धः इति न ज्ञायते। शरीरावयवेषु यत्र कुत्रचित् विकारः स्यात्। तस्मात् कानशब्दस्यैव अक्षिसम्बन्धित्वं ज्ञायते। कानशब्देनैव अक्षिसम्बन्धित्वमपि ज्ञायते। किन्तु व्याख्याकारैः कौमुदीकारेण तत्र किं कृतम्, अक्षिसम्बन्धि काणत्वविशिष्टः इति व्याख्यातमस्ति। अक्षिसम्बन्धित्वम् इति कुतः वक्तव्यं? काणत्वविशिष्टः इत्येव उच्यताम् इति तत्र एकः प्रश्नः। तस्य समाधानं तैः कृतं। द्वौ ब्राह्मणौ इति व्यवहारः अस्ति। द्वौ ब्राह्मणौ इति तत्र ब्राह्मणप्रातिपदिकोत्तरस्य प्रत्ययेनैव द्वित्वं ज्ञायते। तथापि द्वौ इति प्रयोगः अस्ति, तस्य वैयर्थ्यं स्यात्। तत्र अङ्गीक्रियते। द्वौ ब्राह्मणौ इति प्रयोगः आर्षः अपि वर्तते। तत्र यथा प्रयोगः कृतः तद्वदत्रापि आलोचनीयम् इति नागेशभट्टेनापि तत्यक्तं, प्रसङ्गादुक्तम्। एवञ्च येनाङ्गविकारः इत्यादि सूत्रेण अध्यासः अहं काणः इत्यस्य प्रमाणतया, अध्यासविषये अहं काणः इत्यस्य विषये तत्र सूत्रं प्रमाणम् इति ते श्रीनिवासतीर्थैः उक्तं। तत्र युगपदेव देहेन्द्रियादीनाम् आत्मनि अध्यासः इति उक्तं तेन। तत् कथं वक्तुं शक्यते? यतोहि देहस्य एवम् इन्द्रियस्य च भेदः प्रमितः।
परस्परं भिन्नयोः मध्ये युगपत् तयोः एकत्र अध्यासः वक्तुं न शक्यते। यथा शुक्तौ रङ्गरजतयोः युगपत् अध्यासः नैव केनापि क्रियते, तद्वत् देहेन्द्रिययोः युगपत् आत्मनि अध्यासः इति वक्तुं नैव शक्यते इति न्यायामृतकारैः उक्तं। तदुपरि सिद्धिकारः समाधानं वक्तुं प्रयतते। तत्र येन रूपेण भेदः निश्चितः ययोः पदार्थयोः तयोः एकत्र अध्यासः युगपत् न शक्यते इति सम्यगेव, किन्तु येन रूपेण भेदः ययोः पदार्थयोः मध्ये न निश्चितः तयोः युगपदध्यासः शक्यते एव। देहादिन्द्रियमन्यत् इन्द्रियात् देहः अन्यः इति भेदः वर्तते। भवतु ब्राह्मणात् कानः अन्यः काणात् ब्राह्मणः अन्यः इति भेदः अस्ति वा? नास्ति इति अद्वैतसिद्धिकारः वदति। तत्र अतः युगपत् ब्राह्मणोऽहं काणः इति अध्यासः शक्यते, देहोऽहम् इन्द्रियमिति अध्यासः न शक्यते, यतोहि तयोः तेन रूपेण भेदः वर्तते इति कृत्वा, इन्द्रियत्वेन रूपेण देहत्वेन रूपेण भेदः अस्ति इति कृत्वा, ब्राह्मणत्वेन रूपेण काणत्वेन रूपेण तयोः भेदः नास्ति, अतः युगपदध्यासः शक्यते इति तन्मतं। तत्र केन उक्तं तत्र भेदो नास्ति, भेदप्रत्ययः नास्ति इति केन उक्तं? तरङ्गिणीकारैः इदं समाधानम् उक्तं। ब्राह्मणस्य अक्षिकानम् इत्यपि प्रत्ययः अस्ति, तत्र ब्राह्मणस्य एवं तत्र कानपदार्थस्य च भेदः स्पष्टः। ब्राह्मणस्य अक्षिकानम् इति उच्यते मया, तत्र भेदः प्रमितः, तस्मात् तत्र भेदप्रत्ययः वर्तते। तेनापि रूपेण भेदः निश्चितः एव, तस्मात् त्वया ब्राह्मणोऽहं कानः इति युगपत् अध्यासः वक्तुं नैव शक्यते इति तरङ्गिणीकाराणां व्याख्यानं। कण्टकोद्धारकारैः किञ्चित् स्वरसम् इतोपि उक्तमस्ति, तत् सम्यगस्ति। किमित्युक्ते देहादिन्द्रियमन्यत् इन्द्रियाद्देहः अन्यः इति भेदः अस्ति इति सिद्धिकारैरेव भाषितं सम्यक्। अयञ्च भेदः सामान्यभेदः। यथा घटः पटात् भिन्नः, पटः घटात् भिन्नः इत्युच्यते चेत् कीदृशः भेदः अत्र प्रतीयते? घटत्वावच्छिन्नप्रतियोगिताकः भेदः पटत्वावच्छिन्ने प्रतीयते। एवमेव पटत्वावच्छिन्नप्रतियोगिताकः भेदः घटत्वावच्छिन्ने प्रतीयते इति स्थितिः। एवं सति यः कोऽपि नीलघटः पीतपटात् अभिन्नः इति वदति वा? तयोः मध्ये भेदः न प्रमितः इति वदति वा? सामान्ययोः भेदसद्भावे विशेषयोरपि भेदः नियमेन भवत्येव। तस्मात् कारणात् देहादिन्द्रियमन्यति इन्द्रियाद्देहः अन्यः इत्यत्रापि त्वन्मतानुसारेण ब्राह्मणशब्दः देहविशेष एव, अस्मन्मतानुसारेण चेदपि वक्तुं शक्यते। त्वन्मतानुसारेण कानशब्दः इन्द्रियं बोधयति, ब्राह्मणशब्दः देहं बोधयति। तर्हि देहादिन्द्रियमन्यत् इन्द्रियाद्देहः अन्यः इति सामान्याकारेण भेदस्य सद्भावे विशेषाकारेणापि भेदः प्रमित एव इति कृत्वा ब्राह्मणोऽहं काणः इति युगपदेव अध्यासः नैव शक्यते इति इदमपि खण्डितं। किञ्च भेदमात्रस्य त्वन्मते अध्यस्तत्वं वदति, तर्हि भेदसामान्यस्य अध्यस्तत्वम् अपेक्षते चेत् तर्हि अध्यासस्य सत्यत्वम् अपेक्षते। यतोहि परस्परविरुद्धयोः अध्यासस्य न अभेदस्य सत्यत्वम् अपेक्षते इति। यतोहि परस्परविरुद्धयोः एकतरनिषेधे अन्यस्य विधिः इति न्यायानुसारेण भेदमात्रस्य मिथ्यात्वम् इति चेत् अध्यस्तत्वम् इति चेत्, यथा जीवब्रह्मणोः भेदः अध्यस्तः तथैव देहात्मनोः भेदः अपि अध्यस्तः इति वदति। सर्वोऽपि भेदः अध्यस्तः एव। तर्हि अभेदस्य अध्यस्तत्वं नैव वक्तुं शक्यते, यतोहि विरोधिरूपत्वात्। तदुपपादयन्ति व्यासतीर्थाः। मिथ्यात्वं नाम किम्? अधिष्ठानज्ञान अबाध्य अत्यन्ताभावप्रतियोगित्वं मिथ्यात्वम् इत्युक्ते शुक्तिविषयकज्ञानेन तत्र बाधः कस्य? रजतस्य। रजत अत्यन्ताभावस्य बाधो नास्ति। तादृशरजत अत्यन्ताभावप्रतियोगित्वं रजते वर्तते इति कृत्वा रजतस्य मिथ्यात्वं सिद्ध्यति इति। एवमेव सत्यत्वं नाम किं तर्हि? अधिष्ठानज्ञान
बाध्य अत्यन्ताभावप्रतियोगित्वम् इति वक्तव्यं। यथा रूपवति घटे केनचित् प्रतारकेन पुरुषेण उक्तं रूपं नास्ति इति, सः घटं पश्यति, तदानीम् अधिष्ठानरूपघटज्ञानेन तत्र किं ज्ञायते, रूप अत्यन्ताभावः बाध्यते, तत्प्रतियोगित्वं रूपे वर्तते, रूपञ्च सत्यम् इति कृत्वा सत्यपदार्थः इति कृत्वा सत्यत्वं नाम अधिष्ठानज्ञानबाध्य अत्यन्ताभावप्रतियोगित्वम् इति जातम्। इदानीं भेदमात्रस्य अध्यस्तत्वं वक्तव्यं चेत् भेदस्य तादृश अत्यन्ताभाव अधिष्ठानज्ञान अबाध्य अत्यन्ताभावप्रतियोगित्वं वक्तव्यं। तर्हि किं भवति, भेदस्य अत्यन्ताभावः एव अभेदः, अभेदस्य अत्यन्ताभावः एव भेदः इति अस्ति स्थितिः। तर्हि भेदस्य अत्यन्ताभावः अधिष्ठानभूतब्रह्मज्ञानेन अबाध्यः इत्युच्यते चेत् तर्हि अभेदस्य सत्यत्वमेव आगतं। यतोहि अभेदः अत्यन्ताभावरूपः, सः ब्रह्मज्ञानेन न बाध्यते इति चेत् तस्य सत्यत्वमेव वक्तव्यम्। इतरज्ञानेन बाध्यते चेत् प्रातिभासिकत्वम् आयाति, तद्धैर्येण तेन वक्तुं नैव शक्यते। ब्रह्मज्ञानेनापि न बाध्यते चेत् तस्य सत्यत्वमेव। किञ्च अभेदस्य अध्यस्तत्वं वक्तव्यं चेत् भेदस्य अत्यन्ताभावरूपत्वात् तस्य अधिष्ठानज्ञानेन अबाध्यत्वं वक्तव्यं। तर्हि भेदस्य वैपरीत्येन सत्यत्वं सिद्ध्यति। भेदः यदि प्रतियोगी तर्हि अभेदस्य सत्यत्वम्, अभेदः यदि प्रतियोगी तर्हि भेदस्य सत्यत्वम् इति उभयतापि भेदस्य वा अभेदस्य वा सत्यत्वं वक्तव्यमेव इति सिद्ध्यति। तत्र सिद्धिकारः शङ्कते, सर्वं सम्यक्, अयञ्च न्यायः एकस्य निषेधे अन्यतरस्य विधिः इति न्यायः यत्र धर्मी सन् तत्रैव वक्तुं शक्यते। यथा वन्द्यासुतस्य श्यामत्वाभावे गौरत्वं सिद्ध्यति इति कोऽपि वक्तुं शक्नोति वा? यतोहि वन्द्यासुतरूपधर्मिपदार्थस्यैव अभावात्। तद्वत् प्रकृते देहः स्वरूपेणैव अध्यस्तः, तस्मात् भेदो नास्ति चेत् अभेदः, अभेदो नास्ति चेत् भेदः इति वक्तुं व्यवहर्तुं त्वया नैव शक्यते इति सिद्धिकारेण उक्तं। तत्र एवं सिद्धिकारः अग्रे वदिष्यति इति मत्वा न्यायामृतकारेरेव मूले एव अस्य समाधानम् उक्तमस्ति। किमित्युक्ते, स्वरूपेण अध्यस्तत्वं सम्यक्, तत्र निषेधः न कर्तुं शक्यते। इदानीम् अस्माकं विचारः कुत्र अस्ति? धर्मी कः? देहः धर्मी वा? नास्ति। देहप्रतियोगिकः अध्यासः आत्मनि वर्तते इति वक्तव्यं। तर्हि आत्मा एव धर्मी, आत्मा तु स्वरूपेण अध्यस्तः नास्ति। तस्मात् तत्र देहप्रतियोगिकः भेदः वक्तुं शक्यते एव। यथा शुक्तिरूप्यस्थले इदं रजतम् इति ज्ञानं जातं, तदनन्तरं नेदं रजतम् इति बाधज्ञानं जायते। बाधज्ञाने कथं तत्र भासते इति चेत् इदं रजतभिन्नम् इति जातं, नेदं रजतं, तत्र नयः भेदः अर्थः इति स्वीक्रियताम्। तथा च रूप्यं तत्र स्वरूपेण अध्यस्तं, तथापि तत्प्रतियोगिकभेदः शुक्तौ बाधज्ञानेन विषयीक्रियते। तद्वत् देहः स्वरूपेण अध्यस्तः इति त्वया उच्यते चेदपि तत्प्रतियोगिकभेदो वा तत्प्रतियोगिक अभेदो वा आत्मनि वक्तुं शक्यते एव। कः क्लेशः? न कोऽपि क्लेशः इति व्यासतीर्थैः तत्र उक्तमस्ति। अपि च एतावत्पर्यन्तं यद्विचारितम्, अहं ब्राह्मणः, अहं मनुष्यः इत्यादि प्रत्ययानाम् अध्यासिकत्वं तदपि नास्ति। तत्र तैः श्लोकः आरच्यते, अहं देही इति वच्चाहं गेहि इति प्रत्ययः इत्यादिकं, ब्राह्मणोऽहं मनुष्योऽहम् इत्यादिस्तु प्रमैवनः इति श्लोकः वर्तते। तस्य व्याख्यानं कुर्वन्ति ते, अहं ब्राह्मणः इति ज्ञानम् अहं मनुष्यः इति ज्ञानं प्रमैव। कुतः? ब्राह्मणशब्दार्थः ब्राह्मणत्वावच्छिन्नं शरीरमिति नार्थः, किन्तु ब्राह्मणत्वावच्छिन्नशरीरविशिष्टः इति अर्थः। एवमेव मनुष्यः इति स्थलेपि। तथा च एतादृशप्रत्ययानां प्रमात्वादेव अस्य ऐक्याध्यासे प्रमाणत्वेन उदाहर्तुं न शक्यते। कस्यापि मनुष्यस्य अहं देहः इति प्रतीतिर्नास्ति, मम देहः, मम मनः, मम क्षेत्रम् इत्येव प्रतीतिरस्ति। तस्मात् कारणात् देहात्मैक्याध्यासः नास्ति एव। ननु अहम् अन्धः, अहं बधिरः इति ज्ञानमस्ति खलु, तस्य का गतिः इति चेत् अहमन्धः, अहं बधिरः इत्येतेषामपि चेतनविषयकत्वमेव।
यतो हि मृतशरीरे कोऽपि अन्धः बधिरः इति नैव वदति, तस्मात् चेतनविषयकत्वमेव तस्यापि वक्तव्यम् इति स्थितिः। एतत् सर्वं भवतु। कृशोऽहमिति प्रतीतिः अस्ति, तत्र किमपि वक्तुं नैव शक्यते। कृशत्वं शरीरगतः विकारविशेषः, तस्य कथं त्वया समाधानं वक्तुं शक्यते? तस्मात् तद् आध्यासिकमेव इति वक्तव्यम् इति चेत् तत्र व्यासतीर्थैः विकल्पः क्रियते। सम्यक् कृशोऽहम् इत्यत्र कृशत्वादिकं यद् आत्मनि अध्यस्तम् इति वदति भवान्, तत् कथम् अध्यस्तं? धर्मैक्याध्यासेन अध्यस्तं वा अथवा धर्मी ऐक्याध्यासं विनैव अध्यस्तं वा इति प्रश्नः क्रियते। यथा सर्पस्थभीषणत्वादिकं सर्पस्य रज्जौ अध्यासेनैव आरोप्यते, तद्वत् तादृशदेहाध्यासेनैव कृशत्वादिकम् आरोपितमिति वदति वा? अथवा धर्म्यैक्याध्यासं विनापि यथा स्फटिके लौहित्यबाणं तद्वत् भवान् वदति वा इति प्रश्नः। धर्म्यैक्याध्यासः अस्ति, तद्वदेव अस्माभिः क्रियते इति उच्यते चेत् धर्म्यैक्याध्यासः इदानीमेव खण्डितः, तस्मात् तन्वक्तुं न शक्यते। अस्तु, धर्म्यैक्याध्यासं विनापि धर्मस्य अध्यासः अस्माभिः उच्यते इति चेत् तदपि वक्तुं न शक्यते, यतोहि प्रतीतिद्वयमपेक्षते। इत्युक्ते स्फटिके लौहित्यबाणं यदा भवति तदानीम् अस्माकम् अनुभवः कथमस्ति? स्फटिकः रक्तः, कुसुमं रक्तम् इति प्रतीतिद्वयमस्ति, रक्तप्रतीतिद्वयमस्ति। तद्वत् धर्मैक्याध्यासं विनापि यदि धर्मस्य अध्यासः उच्यते तर्हि तत्र किं भवति? अहं कृशः, देहः कृशः इति प्रतीतिद्वयमपेक्षते। तस्मात् तादृशप्रतीतिद्वयाभावात् उभयतापि आरोपः नैव वक्तुं शक्यते इति। ननु कृशोऽहम् इत्यादि ऐक्याध्याससद्भावात् मम देहः इति भेदप्रतीतिरेव गौणः इति कुतः नोच्यते? कृशोऽहं कृष्णोऽहम् इत्यादि व्यवहारः गौणः इति उच्यते। कुतः? वस्तुतः सर्वेषामपि व्यवहाराणां प्रतीतिमूलकत्वमिति नियमो नास्ति। केषाञ्चन व्यवहाराणामेव प्रतीतिमूलकत्वं, केषाञ्चन व्यवहाराणां प्रतीत्यमूलकत्वमपि वर्तते। कथमित्युक्ते मञ्चाक्रोशन्ति सिंहो देवदत्तः इत्यत्र स्थलेषु तत्र प्रतीतिः नापेक्षते, व्यवहारमात्रं। तद्वत् अत्रापि कृशोऽहं कृष्णोऽहम् इत्यादि स्थलेष्वपि प्रतीतिमात्रम् उच्यतां, व्यवहारमात्रम् उच्यतां, प्रतीतिः मास्तु इति चेत् मया उच्यते कृशोऽहमिति ऐक्याध्यासप्रतीतिरेव भवतु, तद्वशात् मम देहः मम गृहम् इत्यादीनां प्रतीतीनां गौणव्यवहारः भवतु। यथा राहोः शिरः घटस्य स्वरूपम् इति उच्यते, तद्वत् अस्यैव गौणव्यवहारो भवतु इति तेन शङ्कितं चेत् अस्माभिः क्लृप्तं कल्पनीयम्, अक्लृप्तं नैव कल्पनीयं। देहात्मविवेकवतां कथं ज्ञानं भवति? देहादात्मा अन्यः, आत्मनः सकाशात् देहः अन्यः इति भेदः क्लृप्तः। एवञ्च कृशोऽहम् इत्यादीनां प्रतीतीनामपि गौणत्वं क्लृप्तं, त्वया अक्लृप्तं कल्प्यते। एकत्र अक्लृप्तम् अत्र कल्प्यते चेत् तवैव गौरवम्। अस्माभिः सर्वत्र क्लृप्तमेव अत्र कल्प्यते इति कृत्वा अस्माकं लाघवमस्ति इति कृत्वा दोषो नास्ति। किञ्च पश्वादीनामपि देहात्मैक्यभेदः अपेक्ष्यते इति अनुव्याख्याने तृतीयाध्याये श्रीमदाचार्यैरुक्तं। जातमात्रा मृगा गावः हस्तिनः पक्षिणो जषाः भयाभयस्वभोगादौ कारणानि विजानते अस्मृतौ पूर्वदेहस्य कथं तद्विज्ञानं भवेत् इति अनुव्याख्याने श्रीमदाचार्यैः समर्थितं। तत्र एवमर्थः वर्तते, जातमात्राणाम् अन्यव्यापाररहितानां मृगादीनामपि स्तन्यपानादौ प्रवृत्तिः दृष्टा। तत्र उपदेशः नास्ति। स्तन्यपानं तव इष्टसाधनम् इति उपदेशः अस्ति वा? नास्ति। तर्हि तत्र किं प्रमाणमिति वक्तव्यम्? अनुमानमेव प्रमाणम्। अणुमित्यात् सः स्तनन्दयः प्रवर्तते इति वक्तव्यं। तर्हि तत्र अनुमानस्य आकारः कः? स्तन्यपानं मदिष्टसाधनं यतेदम् इति प्राग्भवे मत्कृतस्तन्यपानवत् इति अनुमानेन तत्र प्रवृत्तिः वक्तव्या। अनुमानं प्रमाणमित्युक्तं चेत् तत्र व्याप्तिस्मृतिः अपेक्षते। व्याप्तिस्मृतौ देहान्तरस्मृतिः अपेक्षते। देहान्तरस्मृतिः व्याप्तिस्मृतौ कुतः अपेक्षते इत्युक्ते व्याप्तेः स्वरूपं किमस्ति इत्युक्ते
तदभाववदवृत्तित्वं वा हेतुव्यापकसाध्यसामानाधिकरण्यं वा व्याप्ते स्वरूपमिति वक्तव्यं। तत्र तदभाववत् इत्यनेन मथुप्रत्ययेन अधिकरणमेव विवक्षते। एवमेव हेतुव्यापकसाध्यसामानाधिकरण्यम् इत्यत्रापि सामानाधिकरण्यगर्भिता व्याप्तिरस्ति। अथवा हेतुव्यापकत्वांशनिवेशे व्यापकत्वं नाम तदधिकरणवृत्ति अत्यन्ताभावप्रतियोगित्वं वा भेदीयप्रतियोगितानवच्छेदकत्वं वा इति वक्तुं शक्यते। सर्वत्रापि अधिकरणस्य प्रवेशो वर्तते एव द्विविधा व्याप्तौ। तस्मात् कारणात् एवमेव नाम अस्मन्मता कण्टकोद्धारकारैः तदपि सूचितं। किमित्युक्ते अत्र अङ्गीकृत्य श्रीनिवासतीर्थैः सामानाधिकरण्यगर्भिता व्याप्तिः इति उक्तमस्ति। कण्टकोद्धारकारैः अस्मन्मतानुसारेण अनुपपत्तिरेव व्याप्तिः इति उक्तं। श्रीमदाचार्यैः एवं तर्कताण्डवे व्यासतीर्थैः यद्देशकालसम्बन्धस्य पदार्थस्य यद्देशकालसम्बन्धपदार्थेन विना अनुपपत्तिः तेन तस्य व्याप्तिः इति अनुपपत्तेरेव व्याप्तित्वम् अस्मन्मतानुसारेण। किन्तु इदं परमतम् अङ्गीकृत्य अत्र प्रवर्तते इति चिन्ता। एवञ्च अत्र अधिकरणं प्रविष्टमस्ति। अधिकरणं प्रविष्टं चेत् स्तन्यपानं नाम अवयवसंयोगः, तस्य अधिकरणं शरीरमेव। शरीरञ्च एतादृश अवयवविशेषविशिष्टम् इति न स्मृतं चेदपि अधिकरणत्वेन रूपेण अथवा शरीरत्वेन वा रूपेण सामान्याकारेण तत्र स्मृतौ अपेक्षते एव इति कृत्वा देहान्तरस्मृतिरस्ति इदानीन्तनदेहज्ञानमपि वर्तते इति कृत्वा देहेषु व्यावृत्तत्वरूपं धर्मं पश्यन् आत्मनि अनुस्यूतत्वरूपञ्च धर्मं पश्यन् कथं तस्य पुरुषस्य अथवा बालकस्य देहात्मैक्यध्यासः स्यात् इति व्यासतीर्थैः शङ्का कृता। तदुपरि सिद्धिकारः शङ्कते। अत्र भवद्भिः किमुक्तं व्याप्तिस्मृतौ घटकतया अधिकरणं प्रविष्टमस्ति। अधिकरणं ज्ञातव्यं चेत् तत्र शरीरमेव अधिकरणत्वेन रूपेण शरीरस्य प्रवेशो वर्तते इति। तन्मास्तु। कुतः? यतोहि व्याप्त्यनुभवकाले एव दृष्टान्तस्य अपेक्षा, व्याप्तिस्मृतिकाले दृष्टान्तस्य अपेक्षा नास्ति। दृष्टान्तघटकतया एव भवद्भिः अधिकरणस्य प्रवेशो वक्तव्यः, न तु व्याप्तिस्मृतिघटकतया इति सिद्धिकारः वदति। तत्र तरङ्गिणीकारैः समाधानमुक्तम्। अस्मदुक्तमर्थम् अन्यथा मन्यमानः शङ्कते इति व्याख्यानं क्रियते तैः। किमित्युक्ते अस्माभिः किमुक्तं व्याप्तिस्मृतौ सहचारज्ञानं कारणमिति नैव कुत्रापि उक्तं। यतोहि दृष्टान्तापेक्षा कुतः सहचारज्ञानसिद्ध्यर्थमेव दृष्टान्तस्य अपेक्षा। सहचारज्ञानस्य कारणत्वं व्याप्तिस्मृतिं प्रति अस्माभिः नोक्तं। किं नाम सामानाधिकरण्यगर्भव्याप्तिं प्रति तस्य तावत् साध्याधिकरणविषयकत्वम् अस्ति। सामानाधिकरण्यगर्भितव्याप्तो वा पूर्वपक्षीयव्याप्तो वा साध्याधिकरणविषयकत्वम् अस्ति इति कृत्वा अस्माभिः तत्स्मरणम् अपेक्षते इति उक्तं। तावदेव। दृष्टान्तस्य अपेक्षा नास्ति चेत् मास्तु नाम अस्माभिः तद्नैव उक्तं। सः अन्यथा अस्मदभिप्रायं गृहीत्वा अत्र सिद्धिकारः शङ्कते इति तरङ्गिणीकारैः उक्तम्। एवञ्च एतादृशप्रतीतिसद्भावात् देहात्मनोः अध्यासः वक्तुं नैव शक्यते। स्तनन्दयोदाहरणेन किं कृतं भवता? वृद्धस्यापि उदाहरणमस्ति, प्रत्यभिज्ञाप्रमाणमस्ति। योऽहं बाल्ये पितरौ अन्वभूवं सोऽहं स्थविरः इदानीं नप्तॄन् पश्यामि इति प्रत्यभिज्ञा अस्ति। तत्र योऽहं सोऽहम् इत्यनया प्रत्यभिज्ञया आत्मनः अनुस्यूतत्वं तेन ज्ञायते। बाल्ये वयसि एवं इदानीं वृद्धवयसि इत्यनेन देहविशेषयुक्तयोः देहयोः भेदमपि जानाति। बाल्यावस्थायुक्तदेहः अन्यः, वृद्धावस्थायुक्तदेहः अन्यः इति देहयोः भेदं च जानाति। एवञ्च अनुवृत्तत्व व्यावृत्तत्वरूपविरुद्धधर्मं दृष्ट्वा देहात्मनोः भेदं साक्षात्करोति इति व्यासतीर्थैः उक्तं। तत्र सिद्धिकारेण उक्तम् इदं साक्षात्काररूपमिति नैव वक्तुं शक्यते। यतोहि देहात्मानौ भिन्नौ विरुद्धधर्माधिकरणत्वात् इति लिङ्गजन्यमेव इति वक्तव्यम् इति सिद्धिकारेण उक्तं। यतोहि अत्र कस्य साक्षात्कारः? विरुद्धधर्मयोरेव साक्षात्कारः। भेदस्य साक्षात्कारो नास्ति। अत्र
तस्मात् तादृशविरुद्धधर्माधिकरणत्वरूपलिङ्गेन भेदस्य साक्षात्कारः त्वया अनुमित्या एव साधनीयः। प्रत्यक्षेन साधयितुं न शक्यते, तस्य साक्षात्कारो नास्ति। ततः किम् इत्युक्ते अध्यासः अपरोक्षरूपः, देहात्मैक्य अध्यासः अपरोक्षरूपः, तस्य अनुमित्या बाधः नैव वक्तुं शक्यते। यतोहि शङ्कः स्पीतः इति यदा प्रतीतिः अस्ति तदानीं शङ्कः श्वेतः शङ्कत्वात् इति अनुमानसहस्रेणापि अयं भ्रमः नैव निवर्तते। बाधः नास्ति इति, तस्मात् कारणात् एवं वक्तुं न शक्यते इति तत्र उक्तं। तत्र किम् उच्यते व्यासतीर्थैः, इदं वाक्यम् उक्तं प्रत्यक्षे धर्मिणि भेदकधर्मसाक्षात्कारस्य भेदसाक्षात्कारनियतत्वात् इति व्यासतीर्थैः उक्तम्। एवं तदर्थः यत्र भेदकधर्मसाक्षात्कारो वर्तते तत्र भेदसाक्षात्कारोऽपि वर्तते। कुतः इत्युक्ते एकस्मिन्नेव विषये अनुमितिसामग्री प्रत्यक्षसामग्री च प्रवर्तेत तर्हि तयोः मध्ये प्रत्यक्षसामग्री एव प्रबला। उदाहरणार्थम् एकस्मिन् पदार्थे ऊर्ध्वतादिविशिष्टे पदार्थे पुरुषत्वव्याप्यकरादिमानयम् इति परामर्शः जायते। एवमेव प्रत्यक्षसामग्री अपि अस्ति, सन्निकर्षरूपा सामग्री वर्तते तत्र। तयोः मध्ये कतरः प्रवर्तते इति जिज्ञासायां प्रत्यक्षसामग्री एव प्रवर्तते, यतोहि पुरुषं साक्षात्करोमि इति अनुव्यवसायबलात्। अनुमितिः नैव तत्र भवति, अयं पुरुषः इति अनुमितिर्नैव भवति। कुतः? एकस्मिन् विषये प्रत्यक्षसामग्र्याः प्रबलत्वम्। एवमेव भिन्नविषये अनुमितिसामग्र्याः प्रबलत्वं। यथा वन्यनुमानस्थले वह्निव्याप्य धूमवान् इति परामर्शविषयक अनुव्यवसायं प्रति सामग्री भवति, प्रत्यक्षसामग्री भवति। एवमेव वह्निविषयक अनुमितिं प्रति सामग्री भवति। तत्र परामर्शविषयक अनुव्यवसायो भवति वा अथवा वन्यनुमितिर्भवति वा इति पृष्टे वन्यनुमितिरेव भवति, परामर्शविषयकप्रत्यक्षं नैव जायते तत्र। कुतः? भिन्नविषययोः प्रवृत्तयोः अनुमितिप्रत्यक्षसामग्र्योः मध्ये अनुमितिसामग्र्याः एव बलवत्वम् इति निश्चितम्। इदानीं प्रत्यक्षे धर्मिणिः आत्मरूपधर्मिणि अथवा देहरूपधर्मिणि वा तत्र भेदकधर्मसाक्षात्कारः वर्तते। स च साक्षात्कारः प्रत्यक्षसामग्रीरूपः, तस्मात् भेदप्रत्यक्षमेव जनयति। तत्रैव विद्यमानम् अनुमितिसामग्रीम् उल्लङ्घ्य भेदप्रत्यक्षमेव जनयति। अतः अनुमितिर्नास्ति, अस्य प्रत्यक्षत्वमेव इति भेदसाक्षात्कारः भेदकधर्मसाक्षात्कारनियतः इति समर्थितं। किञ्च यद्धीर्यत्र प्रतिबन्धिका तत्सामग्री अपि तत्प्रतिबन्धिका इति न्यायः वर्तते। तदनुरोधेन भेदसाक्षात्कार एव अपेक्षते इत्यपि नास्ति, भेदकधर्मसाक्षात्कारेणापि तत्र प्रतिबन्धः वक्तुं शक्यते इति स्थितिः। अतः तत्र बाधकमस्ति इति। यथा तत्र अधोग्रत्वादिकं यदा ज्ञायते, ऊर्ध्वाग्रत्वादिकं ज्ञातं चेदपि ऊर्ध्वाग्रविशेषविशिष्टः वृक्षः इति ज्ञानमस्ति। तादृशसाक्षात्कारं प्रति सामग्री का? ऊर्ध्वाग्रत्वरूप धर्मसाक्षात्कारः एव ऊर्ध्वाग्रत्वविशिष्टः वृक्षः इति ज्ञानं प्रति सामग्री। तादृशसामग्री सद्भावेपि अधोग्रत्वविशिष्टज्ञानं भ्रमः नैव निवर्तते। यावत्कालपर्यन्तं जले वृक्षस्य प्रतिबिम्बः तावत्कालपर्यन्तम् अधोग्रत्वविशिष्टवृक्षस्य तथैव स्थितिरस्ति, न निवर्तते। भवद्भिः किमुक्तं? भेदसाक्षात्कारस्यैव प्रतिबन्धकत्वं न, भेदकधर्मसाक्षात्कारस्यापि प्रतिबन्धकत्वं यद्यत्र प्रतिबन्धिका तत् सामग्री अपि तत्र प्रतिबन्धिका इति न्यायेन उक्तम् इति भवद्भिः उक्तं। तदनुरोधेन अत्र नास्ति, व्यभिचारः अस्ति अस्य नियमस्य। अतः भवद्भिः सः नियमः नैव अङ्गीकर्तुं शक्यते इति तेन शङ्किते। अत्र श्रीनिवासतीर्थैः एवम् उक्तं, भवतु तत्र सोपादिकभ्रमः, अत्र सोपादिकभ्रम एव नास्ति। अधोग्रत्व ऊर्ध्वाग्रत्वादिस्थलेषु सोपादिकत्वात् सः भ्रमः तथैव अनुवर्तते। अत्र स्थले ब्राह्मणोऽहम् इत्यादिस्थलेषु भ्रमत्वमेव नास्ति, सोपादिकत्वं दूरतोपास्तं। यतोहि अहं ब्राह्मण इत्यादिकं प्रमैवनः इति व्यासतीर्थैरेव उक्तं। तस्मात् तस्य भ्रमत्वमेव नास्ति चेत् सोपादिकत्वं दूरतोपास्तम् इति कृत्वा
प्रत्यक्षं प्रमाणमिति देहात्मैक्याध्यासविषये नैव अङ्गीकर्तुं शक्यते इति व्यासतीर्थैः खण्डितम्। एतदुपरि श्रुतिः तत्र प्रमाणमिति यदुक्तं तदपि खण्डयन्ति, एवम् अन्यतानुपपत्तिरपि खण्डयन्ति। तत्र समयावकाशः नास्ति इति कृत्वा अत्रैव विरमामि। श्रीकृष्णार्पणमस्तु।